भगवते वासुदेवाय नमः। ॐ विश्वं विष्णु वषट्कारो भूत भव्य भवत प्रभुः। भूतकृत भूत भृत भावो भूतात्मा भूत भावनः। भूतात्मा परमात्मा च मुक्तानां परमं गतिः। अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवस्थाणो भूतादिनिधि अव्ययः। संभवो भावनो भर्ता प्रभवः प्रभो ईश्वरः। स्वयंभू शंभु आदित्य पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेश पद्मनाभो अमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठ स्थविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अज सर्वेश्वरः सिद्धः सिद्धि सर्वादि अच्युतः। वृषाकपि अमेयात्मा सर्वयोग विनिसृतः। वसु वसुमना सत्य समात्मा संवितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवा। अमृतः शाश्वतस्थाणु वरारोहो महातपा। सर्वगः सर्वविद्भानु विश्वकसेनो जनार्दनः। वेदो वेदविद् अव्यङ्गो वेदाङ्गो वेदविद् कविः। लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृत। चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः। भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः।
अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचिपूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युति अनिर्देश्य वपुः श्रीमानामि आत्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचि दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सनधाता सन्धिमानस्थिरः अजो दुर्मर्शनशास्ता विश्रुतात्मा सुरारिहा गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो अनिमिष सृग्विवाचस्पति उदारधी अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृत संप्रमर्दनः अह संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सकृतः साधु जह्नु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्ट शिष्टकृत् शुचि सिद्धार्थ सिद्धसंकल्प सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुति सागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्ट प्रकाशनः ओजतेजोद्युतिधर प्रकाशात्मा प्रतापनः ऋद्ध स्पष्टाक्षरो मन्त्र चन्द्रांशो भास्कर द्युति अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्य
सत्यधर्मपराक्रमः भूतभव्यभवत्नाथ पवनः पावनो अनलः कामः कामकृतकान्त कामः कामप्रदः प्रभुः युगादिकृत युगावरतो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोक तार तार शूर शौरिजनेश्वर अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभितः महर्धिरिक्थो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतु दामोदरः सहः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररत्विपरमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो अभूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः समीहनः यज्ञ इज्जो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्म
सुघोष सुखद सुहित मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभ धर्मकृद धर्मी सदसक्षरम् अक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतप सोमा पुरुजित पुरुसत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः अजो महार्ह स्वाभाव्योजितामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्ग कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्र गदाधरः वेधास्वाम्बोजितः कृष्णो दृढः सङ्कर्षणो अच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णु गतिसत्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृक्व्यासो वाचस्पति अयोनिजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषकः सन्न्यासकृच्छमशान्तो निष्ठा शान्ति परायणं शुभाङ्गशान्तिदः स्रष्टा कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीव श्री
श्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्मानर्चिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिः वीर शौरि शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिः हरिः कामेव कामपाल कामीकान्त कृतागमः अनिवदेश्य वपुरविष्णो वीरो अदन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रिय स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः विश्वमूर्ति महार्मूर्ति दीप्तमूर्ति अमूर्तिमान अनेकमूर्ति रव्यक्त शतमूर्ति शताननः एकोनैकः सवःकः किन्यततपद्मनुत्तमम् लोकबन्धुलोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषोद्युतिधरः
पीताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवसुन्दरसुन्दो रत्ननाभ सुलोचनः अर्को वाजसन शृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दर कुन्दः पर्जन्य पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यक्रोधो औदुम्बरो अश्वत्थचाणूरान्ध्रनिषूदनः सहसार्चि सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृत् भयनाशनः अणुबृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृत स्वधृत स्वास्य प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीश सर्वकामदः आश्रम श्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अर्ह प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुग विभु रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्ण सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृतः स्वस्ति स्वस्तिभुक स्वस्ति दक्षिणः अरौद्रः कुण्ड
शमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्यु भयापहः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलय प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीश पापनाशनः